अथ लिङ्गधारणस्थलं स्फाटिकं शैलजं वापि चन्द्रकान्तमयन्तु वा बाणं वा सूर्यकान्तं वा लिङ्गमेकं समाहरेत् सर्वलक्षणसम्पन्ने तस्मिन् लिङ्गे विशोदिते पीठस्थिते विषिक्ते च गन्धपुष्पादिपूजिते मन्त्रपूते कलां शैवीं योजयेद्विधिना गुरुः शिष्यस्य प्राणबाधाय लिङ्गे तत्र निधापयेत् तल्लिङ्गं तस्य तु प्राणे स्थापयेदेकभावतः एवं कृत्वा गुरोर्लिङ्गं शिष्यहस्ते निधापयेत् प्राणवद्धारणीयं तत्प्राणलिङ्गमिदं तव कदाचित् कुत्रचिद्वापि न वियोजयदेहतः यदि प्रमादात् पतिते लिङ्गे देहान्महीतले प्राणान् विमुञ्च सहसा प्राप्तये मोक्षसम्पदः इति सम्बोधितः शिष्यो गुरुणा शास्त्रवेदिना धारयेच्छाङ्करं लिङ्गं शरीरे प्राणयो गतः लिङ्गस्य धारणं पुण्यं सर्वपापप्रणाशनम् आधृतं मुनिभिः सर्वैः आगमार्ता विशारदैः लिङ्गधारणमाख्यातं द्विधा सर्वार्थसाधकैः बाह्यमाभ्यन्तरं चेति मुनिभिर्मोक्षकाङ्क्षिभिः चिद्रूपं परमं लिङ्गं शाङ्करं सर्वकारणं यत्तस्य धारणं चित्ते तदान्तरमुदाहृतं चिद्रूपं हि परं तत्त्वं शिवाख्यं विश्वकारणं निरस्तविश्वकालुष्यं निष्कलं निर्विकल्पकं सत्तानन्दपरिस्फूर्तिर्समुल्लासकलामयम् अप्रमेयमनिर्देश्यं मुमुक्षुभिरुपासितं परं ब्रह्म महालिङ्गं प्रपञ्चातीतमव्ययं तदेव सर्वभूतानाम् अन्तस्त्रिस्थानगोचरं मूलाधारे च हृदये भ्रूमध्ये सर्वदेहिनां ज्योतिर्लिङ्गं सदा भाति यद्ब्रह्मेत्याहुरागमाः अपरिच्छिन्नमव्यक्तं लिङ्गं ब्रह्म सनातनम् उपासनार्थमन्तस्तं परिच्छिन्नं स्वमायया लयं गच्छति यत्रैव जगदेतच्छराचरं पुनः पुनः समुत्पत्तिं तल्लिङ्गं ब्रह्म शाश्वतम् तस्माल्लिङ्गमिति ख्यातं सत्तानन्दचिदात्मकं बृहत्वाद् ब्रह्मणत्वाच्च ब्रह्मशब्दाभिधेयकम् आधारे हृदये वापि भ्रूमध्ये वा निरन्तरं ज्योतिर्लिङ्गानुसन्धानम् आन्तरं लिङ्गधारणम् आधारे कनकप्रख्यां हृदये विद्रुमप्रभं भ्रूमध्ये स्फटिकच्छायं लिङ्गं योगी विभावयेत् निरुपाधिकमाख्यातं लिङ्गस्यान्तरधारणं विशिष्टं कोटिगुणितं बाह्यलिङ्गस्य धारणं ये धारयन्ति हृदये लिङ्गं चिद्रूपमैश्वरं न तेषां पुनरावृत्तिः घोरसंसारमण्डले अन्तर्लिङ्गानुसन्धानम् आत्मविद्यापरिश्रमः गुरूपासनशक्तिश्च कारणं मोक्षसम्पदां वैराग्यज्ञानयुक्तानां योगिनां स्थिरचेतसाम् अन्तर्लिङ्गानुसन्धाने रुचिर्बाह्येन जायते ब्रह्मविष्णुश्च रुद्रश्च वासवाद्याश्च लोपकाः मुनयः सिद्धगन्धर्वा दानवा मानवास्तथा सर्वे च ज्ञानयोगेन सर्वकारणकारणं पश्यन्ति हृदये लिङ्गं परमानन्दलक्षणं तस्मात् सर्वप्रयत्नेन शाङ्करं लिङ्गमुत्तमम् अन्तर्विभावयेद्विद्वान् आश्लेषक्लेश एव च अन्तर्धारयितुं लिङ्गम् अशक्ताशक्त एव वा बाह्यं च धारये लिङ्गं तद्रूपमिति निश्चयात् लिङ्गं तु त्रिविधं प्रोक्तं स्थूलं सूक्ष्मं परात्परम् इष्टलिङ्गमिदं स्थूलं यद्बाह्ये धार्यते तनौ प्राणलिङ्गमिदं सूक्ष्मं यदान्तर्भावनामयं परात्परं तु यत्प्रोक्तं तृप्तिलिङ्गं तदुच्यते भावनातीतमव्यक्तं परब्रह्म शिवाभिदम् इष्टलिङ्गमिदं साक्षात् अनिष्टपरिहारतः धारयेधवदानेन शरीरे सर्वदा बुधः मूर्ध्नि वा कण्ठदेशे वा कक्षे वक्षस्थलेऽपि वा कुक्षौ हस्तस्थले वापि धारये लिङ्गमैश्वरं नाभेरधस्थलिङ्गस्य धारणं पापकारणं जटाग्रे त्रिकभागे च मलस्थानेन धारयेत् लिङ्गधारी सदा शुद्धो निजलिङ्गं मनोहरम् अर्चयेद्गन्धपुष्पाद्यै करपीठे समाहितः
बाह्यपीठार्चनादेतत्करपीठार्चनं वरं सर्वेषां वीरशैवानां मुमुक्षूणां निरन्तरं ब्रह्मविष्णुवादयो देवा मुनयो गौतमादयः धारयन्ति सदा लिङ्गम् उत्तमाङ्गे विशेषतः लक्ष्म्यादिशक्तयः सर्वा शिवभक्तिविभावितः धारयन्त्यलिकाग्रेषु शिवलिङ्गमहर्निशं वेदशास्त्रापुराणेषु कामिकाध्यागमेषु च लिङ्गधारणमाख्यातं वीरशैवस्य निश्चयात् ऋगित्याह पवित्रं ते विततं ब्रह्मणस्पते तस्मात् पवित्रं तल्लिङ्गं दार्यं शैवमनामयं ब्रह्मेति लिङ्गमाख्यातं ब्रह्मणा पतिरीश्वरः पवित्रं तद्धि विख्यातं तत्सम्पर्कात् तनुःशुचिः अतप्ततनुरग्न्यो वै आमः संस्कारवर्जितः दीक्षयारगितः साक्षात् नाप्नुयालिङ्गमुत्तमम् अघोरापापकाशीति याते रुद्रशिवातनोः यजुषा गीयते यस्मात् तस्माच्छैवो गवर्जितः यो लिङ्गधारी नियतान्तरात्मा नित्यं शिवाराधनबद्धचित्तः सधारयेत् सर्वमलापहत्यै भस्मामलं चारु यथा प्रयोगम् भस्मामलं चारु यथा प्रयोगम् ॐ तत्सदिति।